या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति विश्रुता या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति विश्रुता या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति विश्रुता या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति विश्रुता या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति विश्रुता या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनोते मह्यं चन्द्रघण्टेति